सर्वत्र गोविन्दनामसङ्कीर्तनं गोविन्दः गोविन्द इति श्रीमद्भागवतमहापुराणं तृतीयस्कन्दः अथ षड्विंशोऽध्यायः श्रीभगवानुवाच अथ ते सम्प्रवक्ष्यामि तत्त्वानां लक्षणं पृथक् यद्विदित्वा विमुच्येत पुरुषः प्राकृतैर्गुणैः ज्ञानं निःश्रेयसार्थाय पुरुषस्यात्मदर्शनं यदाहुर्वर्णये तत्ते हृदयग्रन्थिभेदनम् अनाधिरात्मा पुरुषो निर्गुणः प्रकृतेः परः प्रत्यग्धामा स्वयं ज्योतिः विश्वं येन समन्वितं स एष प्रकृतिं सूक्ष्मां दैवीं गुणमयीं विभुः अभ्यपद्यत लीलया, गुणैर्विचित्रा सृजतिं सरूपाः प्रकृतिं प्रजाः विलोक्यमुमुहि सद्यः स इह ज्ञानगुहया एवं परापि ध्यानेन कर्तृत्वं प्रकृतिः पुमान् कर्मसु क्रियमाणेषु गुणैरात्मनि मन्यते तद्धस्य संसृतिर्बन्धः पारतन्त्र्यं च तत्कृतं साक्षिणो निर्वृतात्मनः कार्यकारणकर्तृत्वे कारणं प्रकृतिं विदुः भोक्तृत्वे सुखदुःखानां पुरुषं प्रकृतेः परं देवहूतिरोवाच प्रकृतेः पुरुषस्यापि लक्षणं पुरुषोत्तम कारणयोरस्य सदसच्च यदात्मकं श्रीभगवानुवाच उवाच नित्यं सदसदात्मकं प्रधानं प्रकृतिं ब्राहुः। अविशेषं विशेषवत् पञ्चभिः पञ्चभिर्ब्रह्म चतुर्भिर्दशभिस्तथा एतच्चतुर्विंशतिकं गणं प्राधानिकं विदुः महाभूतानि पञ्चैव भूरापो अग्निर्मरुन्नभः तन्मात्राणि च तावन्ति गन्धादीनि मतानि मे इन्द्रियाणि दशश्रोत्रं त्वग्रग्रसननासिकाः वाकरौ चरणौ मीढ्रम् पायोर्दशम उच्यते मनोबुद्धिरहङ्कारः चित्तमित्यन्तरात्मकं चतुर्धा लक्ष्यते भेदो वृत्त्या लक्षणरूपया एतावान्येव सङ्ख्यातो ब्रह्मण सगुणस्य सन्निवेशो मया प्रोक्तो यः कालः पञ्चविंशकः प्रभावं पौरुषं प्राहुः कालमेके यतो भयम् अहङ्कारविमूढस्य कर्तुः प्रकृतिमीयुषः प्रकृतेर्गुणसाम्यस्य निर्विशेषस्य मानवी चेष्टा स भगवान् काल अन्तःपुरुषरूपेण कालरूपेण यो बहिः समन्वेत्येश सत्वानाम् ब्रह्मानात्मा माययाम् देवात् क्षुपिदधर्मिन्याम् स्वस्यां यो नौ परः पुमान् आधत्तवीर्यं सासूत महत्तत्त्वं हिरण्मयं विश्वमात्मगतं व्यञ्जन् कूटस्थो जगदङ्कुरः स्वतेजसापिब्रम् आत्मप्रस्वापनं तमः एतत्सत्त्वगुणं स्वच्छं शान्तं भगवतः पदं यदा चित्तं तन्महधात्मकं अविकारित्वं शान्तत्वम् इति चेतसः वृत्तिभिर्लक्षणं प्रोक्तं यता पां प्रकृतिः परा महत्तत्त्वाद् विकुर्वाणाद् भगवद्वीर्यसम्भवात् क्रियाशक्तिरहङ्कारः त्रिविधसमपद्यत वैकारिकस्तैजसश्च तामसश्च यतो भवः मनसश्चेन्द्रियाणां च भूतानां महतामपि सहस्रशिरसं साक्षाद् यमनन्तं प्रचक्षते सङ्कर्षनाख्यं पुरुषं भूतीन्द्रियमनोमयं कर्तृत्वं करणत्वं च कार्यत्वं चेति लक्षणं शान्तघोरविमूढत्वम् इति वा स्यादहं कृतेः वैकारिकाद् विकुर्वाणात् मनस्तत्त्वम् अजायत यत्सङ्कल्पविकल्पाभ्यां वर्तते कामसम्भवः यद्विदुर्यनिरुद्धाख्यं ऋषिकानामधीश्वरं शारधेन्दी साम्राध्यं योगिभीषणैः तैजसा तु विकुर्वाणाद् बुद्धितत्त्वम् अभुत्सति द्रव्यस्फुरणविज्ञानम् इन्द्रियाणामनुग्रहः संशयोत्त विपर्यासो निश्चयस्मृतिर्येव च स्वाप इत्युच्यते बुद्धेः लक्षणं वृत्तितः पृथक् तैजसानिन्द्रियाण्येव क्रिया ज्ञान विभागशह प्राण से ही क्रियाशक्ति बुद्धिर्ज्ञानशक्ति तमसाच भी कुकुर्वादवद्वीचोदिता ते तु शब्दगम् शब्दग शब्दस्य शब्द से दृष्टोलींग तन्मात्रत्वं च नभसो लक्षणं कवयो विदुः भूतानां चित्रधातृत्वं बहिरन्तरम् एव च नबसो वृत्ति वृत्तिलक्षणं नभसः शब्दतन्मात्रात् कालगत्या विकुरवतेह स्पर्शो भवत्ततो वायुः त्वक्स्पर्शस्य च संग्रहक मृद्धत्वं कठिनत्वं च शैत्यं उष्णत्वं एवच एतत् स्पर्शस्य स्पर्शत्वं तन्मात्रत्वं नभस्वतः चालनं व्यूहनं प्राप्तिः नेतृत्वं द्रव्यशब्दयोः सर्वेन्द्रियाणामात्मत्वं वायोर्कामाभिलक्षणम् वायोश्च स्पर्श तन्मात्राद् रूपं धैवेरितादभूत् समुत्थितं ततस्तेजः चक्षुरूपोपलम्भनं द्रव्याकृतित्वं गुणता व्यक्तिसंस्थात्वं एव च तेजस्त्वं तेजसः साध्वी रूपमात्रस्य वृत्तयः द्योतनं पचनं पानम् अदनं हिममर्धनं तेजसो वृत्तय शोषणं क्षुद्रुढेव च तेजसो दैव चोदितात् रसमात्रमभूतस्माद् अम्बोजिह्वा रसग्रहः कषायो मधुरस्तिक्तः कट्मं लयिति नैकदा भौतिकानाम्बिकारेण रसये को क्लेदनं पिण्डनं तृप्तिः प्राणनाप्यायनोन्धनं तापापनोधो भूयस्त्वम् अम्बसो वृत्तयस्वि महा रसमात्राद्विकुर्वानाद अम्बसो दैवचोदिताते गंधमात्रम अभुतस्माते पृथ्वी ग्रानस्तु गंदगघ करंबपूति सौरभ्य शांतो ग्रामलादिभिप्रतक द्रव्या वयव वैशं याधे गन्धये को विभिद्यते भावनं ब्रह्मणस्थानं धारणं सद्विशेषणं सर्वसत्त्वगुणोद्भेदः पृथिवीवृत्तिलक्षणं नभो गुणविशेषोऽर्थो यस्य तत् वायोर्गुणविशेषोऽर्थो यस्य तत्स्पर्शनं विदुः तेजोगुणविशेषोऽर्थो यस्य तच्चक्षुरुच्यते अम्बो गुणविशेषोऽर्थो यस्य तद्रसनं विदुः भोमेर्गुणविशेषोऽर्थो यस्य स ग्राणमुच्यते परस्य दृश्यते धर्मो यपरस्मिन् समन्वयात् अतो विशेषो भावानां भूमादेवोपलक्ष्यते एतान्यसंहत्य यथा महदादीनि सप्तवे कालकर्मगुणोपेतो जगदाधिर्वुपाविशते ततस्तेनानुविद्येभ्यो युक्तेभ्योऽण्डमचेतनम् उत्थितं पुरुषो यस्माद् उदतिष्ठद्धसौ विराटे एतदण्डं विशेषाख्यं क्रमवृद्धैर्दशोत्तरैः तोयाधिभिर्परिवृतं प्रदानीनावृतैर्बहिः यत्र लोकवितानोऽयं रूपं भगवतो हरेः हिरण्मया दण्डकोशाद् उत्थाय सलिलेशयात् तमाविश्य महादेवो बहुधा निर्विभेदकम् निरभिद्यतास्य प्रथमं मुखं ततो ततोऽभवत् वाण्या वह्निरतो नासे प्राणोतो घ्राणयेतयोः घ्राणाद्वायुरभिद्येताम् अक्षिणी चक्षुरेतयोः तस्मात् सूर्यो व्यभिध्येतां कर्णौ श्रोत्रं ततोद्दिशः निर्बिभेदविराजस्तग रोमश्मश्वादयस्ततः तत ओषधयश्चासन् शिष्यं निर्बिभिदे ततः रेतस्तस्माधाप आसन् निरभिद्यत वै गुदं गुदापानो अपाना च मृत्युर्लोकभयङ्करः हस्तौ च निरभिद्येतां बलं ताभ्यां ततस्वराटे पादौ च निरभिद्येतां गतिस्ताभ्यां ततो हरिः नाढ्योऽस्य निरभिद्यन्त ताभ्यो लोहितमावृत नद्यस्तः समभव उदरम निरबिध्यत समुद्रस्त्वेतयोरभूत् अथास्य हृदयं भिन्नं हृदयान्मन उत्थितं मनसश्चन्द्रमा जातो बुद्धिर्बुद्धिर्गिराम्पतिः अहङ्कारस्ततो रुद्रः चित्तं चैत्यस्ततो भवत् येते ह्यव्युत्थिता देवा नैवास्योत्तापनीषतन् पुनराविविशुः कानि तमुत्तापयितुं क्रमात् वह्निर्वाचामुखं बेजे नोदतिष्ठत् तधा विराटे ग्राणेन नासिके वायुः नोदतिष्ठत्तधा विराटे अक्षिणी चक्षुषाधित्यो नोदतिष्ठत्तधा विराट् श्रोत्रेण कर्णौ च दिशो नोदतिष्ठत्तधा विराटे त्वचम्रोमभिरोषध्यो नोदतिष्ठत्तधा विराट् रेतसा नोदतिष्ठत् तधा विराट् गुदं मृत्युरपानेन नोदतिष्ठत् तधा विराट् हस्ताविन्द्रो बलेनैव नोदतिष्ठत्तधा विराट् विष्णोर्गत्यैव नोदतिष्ठत्तधा विराट् नाढेर्नध्यो लोहितेन नोदतिष्ठत्तधा विराट् क्षुद्रुभ्यां मुदरं सिन्दोर्नोदतिष्ठत्तदा विराट् हृदयं मनसा चन्द्रो नोदतिष्ठत्तधा विराट् बुद्ध्या ब्रह्मापि हृदयं नोदतिष्ठत्तथा विराट् रुद्रोऽभिमत्या हृदयं नोदतिष्ठत् तथा विराट् चित्तेन हृदयं चैत्यः क्षेत्रज्ञः प्राविशद्यथा विराट् तथैव पुरुषः सलिलादूततिष्ठत् यथा प्रसुप्तं पुरुषं प्राणेन्द्रियमनोदयः प्रभवन्ति विनायेन नोत्थापयितुमोजसा तमस्मिन् प्रत्यगात्मानं धिया योगप्रवृत्तया भक्त्या विरक्त्या ज्ञानेन विविच्यात्मनि चिन्तयेत् ॐ इति श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायां तृतीयस्कन्दे कपिलेयो तत्त्वसमाम्नाये षड्विंशोऽध्यायः सर्वत्र गोविन्दनामसङ्कीर्तनं गोविन्द गोविन्द